अमृते अमृतम् ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनोहृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगुम् हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि आहो मे रेतसि श्रिताः रेतो हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि पृथिवी मे शरीरे श्रिताः शरीरगुम् हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि ओषधि वनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि इन्द्रो मे बले श्रितः बलगुम् हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि पर्जन्यो मे मूर्ध्ये श्रितः मूर्धा हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि आत्मानात्मनि श्रितः आत्मा हृदये हृदयम् मयि अहमृते अमृतम् ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनर्प्राणः पुनरागोतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः ॐ अस्य श्रीरुद्राध्यायप्रश्नमहामन्त्रस्य अघोरऋषिः अनष्टुच्छन्दः सङ्गर्षणमोर्जस्वरूपो योऽसावादित्यः परमपुरुषस्य रुद्रो देवता नमः शिवायेति बीजम् शिवधरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मने दर्जनेभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरोढमशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करदलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायै वशट् निरोढमशुबन्धात्मने कवचाय हुम् ज्योतिष्ठोमात्मने नेत्रत्रयाय भूषट् सर्वकृत्वात्मने अस्त्राय भजे भोर्भुवस्वरोभिजिग्रन्थः ध्यानम् आपादानहस्तलान्तभुवनब्रह्माण्डमाविस्फुरज्योतिस्ताटिकलिङ्गमौलविलसत्पूर्णेन्द्रमान्ताभृतैः हस्तोकाप्लुतमेकमेशमनिशमुद्रानपाकाण्डबन्धादेशिखसिद्धये दुर्मलम् विप्रोभिरिन्द्रेक्षिमम् पीठम् यस्य धरित्रे जलधरकलशम् लिङ्गमाकाशमूर्तिम् नक्षत्रम् पुष्पमाल्यम् गहननकुसुमम् चन्द्रमह्यङ्गनेत्रम् कुक्षिः सप्तसमुद्रम् हिमगिरिशयनम् सप्तपादालपादम् वेदम् वक्त्रम् षडङ्गम् दशदिशिवसनम् दिव्यलिङ्गम् नमामि ब्रह्माण्डौ व्याप्तदेहाभसितहिमरुजा भासमाला भुजङ्गैः कण्ठे काला कमद्दा कलितशशिकला कण्डकोदण्डहस्ताः रक्षारुद्राक्षमाला प्रकटितविभवा शाम्भवा मूर्तिभेदा रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्।